श्री गुरुभ्यो नमः। वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्यास्युस्तन्नमामि गजाननम्। विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्धधारिणे। कार्यक्रमेऽस्मिन् समुपस्थिताः विद्वांसः तथा गंगानाथ झा परिसरस्य निदेशकाः आचार्याः त्रिपाठिमहाभागाः सर्वेभ्यो भवद्भ्यः मत्पक्षतः प्रणामपुरस्सरं स्वागतं व्याहृत्य पूर्वनिश्चितं विषयं यथामति यथाकालं प्रस्तोष्यामि। अधिकार विवेचनम्, अधिकार विमर्शः इति अद्यतनः विषयः। पूर्वमीमांसा शास्त्रे 12 अध्यायेषु अधिकाराध्यायः इति षष्ठाध्यायः प्रसिद्धः। तस्मिन् अध्याये अधिकार स्वरूपं किं, वेदोक्त कर्मसु के च अधिकारिणः, केषां कीदृशं सामर्थ्यं कर्मसु भवितुमर्हति, सति सामर्थ्ये कथमनुष्ठानं, तदभावे कथमनुष्ठानम् इति बहवः विषयास्तत्र प्रतिपादिताः। अयम् अधिकाराध्यायः अष्टभिः पादैः ग्रथितः। 12 अध्यायेषु तृतीयाध्यायः, षष्ठाध्यायः एवं दशमाध्यायश्च अष्टभिः पादैः ग्रथिताः। इतरे अध्यायाः 4 पादैः आरचिताः सन्ति। अस्मिन् षष्ठे अधिकाराध्याये भूयांसः विचाराः उपस्थापिताः एतत् सम्बन्धिनः। तत्र यथामति केचन विषयाः एतत् सम्बन्धिनः मया अद्य प्रतिपाद्यन्ते। यदा अस्माभिः किञ्चित् फलोद्देशेन प्रवृत्तिः क्रियते, विशिष्य शास्त्रोपदिष्टेषु कर्मसु यदा प्रवृत्तिर्जायते तदानीं के नियमाः तत्र भवेयुः, ते नियमाः कीदृशाः, कथं तेषां परिपालनम्, अनुष्ठाने तेषां नियमः कः इत्यादयः बहवो विचाराः अवधेयाः भवन्ति। लोके अपि अस्माभिः नियमाः परिपाल्यन्ते। कैश्चिदुच्यते नियमाः अनुग्रहार्थं ऋषिभिः प्रणीताः इति। ते नियमाः अस्माकं अनुग्रहानेव जनयन्ति, न तु बन्धम्। तस्मात् तादृशाः नियमाः के भवन्ति इति अत्र अधिकारविधिसन्दर्भे अधिकारनिरूपणावसरे अवलोकयामः। यदा षष्ठाध्यायः अधिकाराध्यायः इति अस्माभिः अवलोक्यते, विचारः क्रियते, तदानीम् अधिकारनिरूपणस्य का संगतिः इति पूर्वाध्यायेन सह द्रष्टव्या भवति। संगतौ ज्ञातायामेव विषयस्य पूर्वापरीभावः पूर्वोत्तरभावः स्पष्टो भवति। द्वितीयाध्यायः कर्मभेदनिरूपणपरः, तृतीयाध्यायः अंगांगीभावनिरूपणपरः,
चतुर्थाध्यायः प्रयोज्य प्रयोजकभावनिरूपणपरः, पंचमाध्यायः अनुष्ठान क्रमनिरूपणपरः। एवं चतुर्भिः पंचभिः अध्यायैः, प्रथमाध्यायः वस्तुतः प्रमाणाध्यायः, साक्षात् अनुष्ठाने तेषां प्रमाणानां तथा सम्बन्धः नास्ति, धर्मे प्रमाणानां भूमिका भवति इति कृत्वा अनुष्ठानं तावत् द्वितीयाध्यायादारभ्य एव क्रियते। उत्पत्तिविधिः द्वितीयाध्यायस्य विषयः, विनियोगविधिः तृतीय-चतुर्थाध्यायोर्विषयः, प्रयोगविधिः पंचमाध्यायस्य विषयः, अधिकारविधिः षष्ठाध्यायस्य विषयः इति कृत्वा अत्र पूर्वोक्तकर्मानुष्ठानस्य यः क्रमः निश्चितो भवति, तादृशक्रमनिश्चितस्य कर्मणः अनुष्ठानार्थं कश्च अधिकारी इति यदा अधिकारनिरूपणं तत्र उपतिष्ठते, तदानीम् अधिकारस्वरूपं षष्ठाध्याये निरूप्यते इति कृत्वा पूर्वाध्यायेन सह अधिकाराध्यायस्य हेतुहेतुमद्भावसंगतिः उच्यते। एवं आदौ एव अधिकारः अथवा अधिकारी निरूप्यते चेत् पश्चात् कर्मस्वरूपं निष्पादयितुं शक्यते खलु इति कदाचित् आशंका जायेत। एताम् आशंकां परिहर्तुं भट्टपादाः इमां कारिकाम् इत्थं तत्र प्रणयन्ति। भारो यो येन वोढव्यः स प्रागातोलितो यदि तदा कस्तस्य वोढेति युक्तं कर्तृनिरूपणम्। भारः आदौ ज्ञातव्यः। यदि आदौ भारः ज्ञातव्यश्चेत् पश्चात् तादृशं भारं वोढुं कस्समर्थः इति अधिकारनिरूपणम् अथवा तादृश भारं वोढुं सामर्थ्यं कस्य भवति इति विवेचनं तु पश्चादेव भवितुमर्हति इति कृत्वा आदौ कर्मस्वरूपज्ञानम् अपेक्षितं। तत्पश्चादेव तादृश कर्मणः ज्ञाने अवगते तदनुष्ठानार्थं कः योग्यः, कश्च अधिकारी भवितुम् अर्हति इति विषयः संगतो भवति इति कृत्वा कर्मणः स्वरूपादिकम् अनुष्ठानस्य क्रमादिकम् आदौ विनिश्चित्य पश्चात् तत्र एतादृश विशिष्टस्य कर्मणः अधिकारः कस्य, अधिकारी कः भवितुमर्हति इति कृत्वा षष्ठाध्यायः पश्चादेव पूर्वोत्तरभावः इदानीं संगतिस्तु सिद्धा। सिद्धायां संगत्यां कथं पूर्व विषयस्य अस्य च संबन्धः, पूर्वोत्तरभावस्तु सिद्धः। अतएव अस्माभिः यदा विधेः भेदाः अवलोकिताः, तस्य चत्वारः भेदाः अस्माभिः अनुष्ठानोपयोगितया अत्र विमृष्टाः। उत्पत्तिविधिः, विनियोगविधिः, प्रयोगविधिः, अधिकारविधिश्चेति विधेश्चातुर्विध्यम् अस्माभिः पूर्वमेव अवालोकी। तत्र यदा उत्पत्तिविधिना कर्म फलोद्देशेन विधीयते तदानीं किं भवति, यागेन किञ्चिदिष्टं भावयेत् इत्येव बोधः भवति। अग्निहोत्रं जुहोति इति यदा उत्पत्तिवाक्यम् उत्पत्तिविधिरस्माभिः अवलोक्यते तदानीं किम् अस्माभिः वाक्यार्थः उपपाद्यते, अग्निहोत्राख्येन कर्मणा इष्टं भावयेत्। इष्टं भावयेदिति यदा सामान्य ज्ञानं भवति तदानीं प्रवृत्तिस्तु न भवति। इष्ट विशेष ज्ञानं यदा भवति तदानीमेव विशिष्य प्रवृत्तिर्भवति इति कृत्वा इदानीं
तद् इष्टं किम् इति निर्णयः क्रियते अधिकारविधिना। अग्निहोत्रं जुहोति इति यदा वाक्येन कर्मणः फलं प्रति करणत्वम् अवगतम्, तेन कर्मणा जायमानं फलं किम् इति विशेष जिज्ञासायाम् अग्निहोत्रं जुहुयात् स्वर्गकामः इत्ययम् अधिकाराख्यो विधिः फलसम्बन्धं बोधयति। अस्य कर्मणः इदं फलम्, एतत् फलं प्राप्तुम् इदं कर्म मया अनुष्ठेयम् इति अनेन विधिना अधिकारविधिना फलसम्बन्धः अवगम्यते। अत एव उच्यते फलस्वाम्यबोधको विधिः अधिकारविधिः इति। यदा अस्माभिः किञ्चित् फलम् इष्यते, यथा अग्निहोत्रं जुहुयात् स्वर्गकामः इति स्वर्गकामः इति पदं श्रुत्वा अत्र यश्च स्वर्गकामी भवति सः अग्निहोत्रं कुर्यात्। अग्निहोत्रहोमेन स्वर्गरूपं फलं भावयेत् सम्पादयेत् इत्येव खलु अर्थः निष्पाद्यते, स्वीक्रियते। परन्तु तावता एव यश्च स्वर्गकामः भवति तेन सर्वेण अग्निहोत्रहोमः कर्तुं शक्यते वा न वा इति इदानीं विचारः कर्तव्यः। सः विचारः इदानीम् अस्मिन् अध्याये उपस्थाप्यते। अस्माभिः पूर्वमेव ज्ञातानि त्रिविधानि कर्माणि नित्य नैमित्तिक काम्यात्मकानि इति। नित्यकर्माणि, नैमित्तिकानि, काम्यानि। इदानीं त्रिषु अपि कर्मसु अधिकार विवेकः, अधिकारी, अधिकारः फलं, तद्वान् अधिकारी। तादृश फलेच्छा कस्य भवति? सः भवति खलु अधिकारी। इदानीं तादृशः यः अधिकारः अर्थात् फलेच्छा यस्मिन् भवति तस्य स्वरूपं, तस्य शास्त्रेण परिगणितः नियमः कः इति अस्माभिः अत्र विवेचनीयः भवति। वस्तुतः षष्ठाध्याये पृथक् पृथक् अधिकरणरूपेण विविच्य विचारः उपस्थापितः, परन्तु मया अस्मिन् सन्दर्भे अधिकाराध्यायः यः भवति तस्य सारं संगृह्य अत्र विषयः उपस्थाप्यते। इदानीं किं भवति? कः भवति अधिकारी? यदा फलकामना भवति, स्वर्गकामः इति पदं यदा शृणुमः, सर्वोऽपि तादृशं फलम् अभिलषत्येव। यश्च तादृशं फलम् अभिलषति तादृशं प्रति खलु अयं यागः प्रवृत्तः। तस्मात् अयं यागः, अयं होमः यश्च फलम् अभिलषति तं प्रति एव खलु विधीयते। तस्मात् स्वर्गकामः सर्वोऽपि एतं यागम् अनुतिष्ठेत्, एतं होमं कुर्यात् इति सामान्यतः अर्थः सिद्ध्यति। परन्तु सः अर्थः अत्र सामान्यतः सिद्धश्चेदपि न विवक्षितः। अतः अधिकारी लक्षणं किं क्रियते? कर्मजन्य फलभोक्तृत्व समानाधिकरणं कर्तृत्वम्। कर्मजन्य फलभोक्तृत्व समानाधिकरणं कर्तृत्वम् इति लक्षणं क्रियते। कर्मजन्यं फलम् अपि च कर्तृत्वम् एतद् यत्र भवति स एव कर्मणः अधिकारी भवति। यश्च कर्मानुष्ठानं करोति स एव फलम् अपि भुङ्क्ते इत्यर्थः। तादृशी योग्यता तस्मिन् स्यात्। कर्मजन्य फलभोक्तृत्व समानाधिकरणं कर्तृत्वम् इति यदा अस्माभिः लक्षणं परिष्कृतं तदानीं ऋत्विजः अपि कर्तारः भवन्ति, परन्तु ते अधिकारिणः न भवन्ति। यज्ञकर्मानुष्ठानार्थं ऋत्विजः अपेक्षन्ते, तेषां कर्तृत्वमस्ति परन्तु फलभोक्तृत्वं नास्ति। तादृश कर्मजन्य फलभोक्तृत्व सामान्याधिकरणं तेषु नास्ति इति कृत्वा ते
अत्र अधिकारिणो न भवन्ति। केवलं ते भृत्या एव स्वीकृताः भवन्ति। अयं यजमानः एतादृश फलविशिष्टः भवतु इति इच्छया एव कर्म कुर्वन्ति। कृतस्य कर्मणः ते भृतिमपि विन्दन्ति, प्राप्नुवन्ति। तस्मात् कर्मजन्य फलभोक्तृत्व समानाधिकरणकर्तृत्वं तेषु नास्ति इति कृत्वा ते अस्मिन् कर्मणि न अधिकारिणः। एवमेव पुत्रेष्टौ वैश्वानरं 12 कपालं निर्वपेत् पुत्रे जाते इति वैश्वानरेष्टिः काचित् विहिता अस्ति। तत्र य एताम् इष्टिं निरूपति तेजस्वी अन्नादः इन्द्रियावी पशुमान् भवति इति तस्याः इष्टेः फलमपि तत्र कीर्तितम् अस्ति। इदानीं वैश्वानरं 12 कपालं निर्वपेत् पुत्रे जाते इति इयम् इष्टिः पित्रा अनुष्ठीयते पुत्रोत्पत्तिं निमित्तीकृत्य। यदा इष्टिजन्यं यत् फलं तत् पुत्रे भवति वा पितरि भवति वा इति इदानीं विचारः कर्तव्यः। परन्तु वाक्यात् इदम् अवगम्यते इष्टिजन्यं यत् फलं तत् पुत्रे भवति, परन्तु इष्टेः कर्ता भवति पिता। इदानीं कर्मजन्य फलभोक्तृत्व समानाधिकरणकर्तृत्वं नास्ति। तस्मात् कथम् इदानीं लक्षणसमन्वयः इति सन्देहे अत्र एवम् उच्यते, इच्छाकर्तृत्वं पितरि वर्तते। मत्पुत्रः एतादृश फलविशिष्टः भवतु इति इच्छया तादृशीम् इष्टिं सः निरूपति, तदर्थं भृतिं सः न स्वीकरोति। अतएव वैश्वानरेष्टौ यद्यपि कर्ता भवति पिता, तथापि फलभोक्तृत्वं पुत्रे एव भवति। एवं पैतृकं कर्म यद्भवति तत्र फलभोक्तारो भवन्ति पितरः, कर्ता भवति पुत्रः। तत्रापि मत्पितरः एतादृश कर्मजन्य फलभोक्तारो भवन्तु इति इच्छया तादृशं कर्म अनुतिष्ठन्ति इति कृत्वा लक्षणं निर्दुष्टं भवति। तस्मादेव उच्यते फलभोक्तृत्व समानाधिकरणकर्तृत्वम् अधिकारित्वम्, अधिकारिणः लक्षणम् इति। स्थिते च एवम् अत्र कथम् अधिकारी निर्णयः क्रियते। यजेत स्वर्गकामः अग्निहोत्रं जुहुयात् स्वर्गकामः इत्यादौ यदा अस्माभिः वाक्यार्थः अवलोक्यते तदानीम् इदम् अवगम्यते, अग्निहोत्र होमः स्वर्गं प्रति साधनम्। यः स्वर्गकामः सः अग्निहोत्रम् अनुतिष्ठेत् इति। अत्र आदावेव पूर्वपक्षी षष्ठाध्याय निरूपणावसरे एव काञ्चन आशङ्काम् उद्भावयति। षष्ठाद्यधिकरणन्यायः इति अयं प्रसिद्धः। इमं प्रसिद्धं न्यायं किञ्चिदत्र उपस्थापयामि। तस्मादेव मया भावना इति विषयः पूर्वेद्युः निरूपितः। तद् सम्बद्धः अयं विषयः इति कृत्वा किञ्चिदत्र उच्यते। षष्ठाद्यधिकरणन्यायः अवश्यं वक्तव्यः। यदा अग्निहोत्रं जुहुयात् स्वर्गकामः इति वाक्यम् अवलोकयामः, अग्निहोत्रहोमः स्वर्गस्य साधनम् इति अस्माभिः अवगम्यते। अग्निहोत्रहोमेन स्वर्गं भावयेदिति। अग्निहोत्रहोमस्य करणत्वं साध्यत्वम्। इदानीं विचारः एवं भवति, अग्निहोत्रहोमेन स्वर्गं भावयेदिति यदा अस्माभिः वाक्यार्थः स्वीक्रियते, अत्र साध्यत्वेन उपस्थितः यः स्वर्गः सः भिन्नपदोपात्तः भवति। अग्निहोत्रं जुहुयात् स्वर्गकामः, जुहुयात् स्वर्गकामः इति पदं स्वीकृत्य विचारयामश्चेत्, जुहुयात् इत्येकं पदं, स्वर्गकामः इत्येकं पदं,
जुहुयादित्यत्र अस्ति अंशद्वयं हू धातुः प्रत्ययः इति तत्र प्रत्ययेन भावना अभिधीयते। इदानीं भावनायाम् अस्माभिः अन्वयः वक्तव्यः। भावनायाम् इदानीं साध्यत्वेन कस्य अन्वयः इति विचार्यमाणे पदान्तरेण उपात्तः स्वर्गः खलु साध्यत्वेन अन्वयं प्राप्नोति। होमेन इष्टं भावयेदिति। इदानीं पूर्वपक्षी किम् अत्र आशङ्कते, भिन्नपदोपात्तः स्वर्गः विलम्बोपस्थितिकः भवति, समानपदोपात्तः यागः शीघ्रोपस्थितिकः भवति। तस्मादिदानीं यागं भावयेत् इत्येव भवतु अन्वयः। किं भावयेत्? यागं भवेत्। यतोहि यागः समानपदोपात्तः भवति इति कृत्वा शीघ्रोपस्थितिकः, स्वर्गः भिन्नपदोपात्तः इति कृत्वा विलम्बोपस्थितिकः, तस्मात् यागं भावयेत्। केन इति पश्चात् विचारयामः। आदौ साध्याकाङ्क्षा खलु पूरणीया। साध्याकाङ्क्षायां शान्तायामेव साधनाकाङ्क्षा उत्तिष्ठति। तस्मादिदानीं समानपदोपात्तत्वात् समानपदश्रुतिः अत्र प्रमाणम्। यथा शब्दभावनायाः साध्याकाङ्क्षायां समानपदोपात्तरूपप्रमाणेन अंशत्रयोपेतायाः आर्थीभावनायाः अन्वयः स्वीक्रियते, तद् अत्रापि साध्याकाङ्क्षायां समानपदोपात्तः धात्वर्थः होमः साध्यत्वेन अन्वयं प्राप्नोतु इति षष्ठाद्यधिकरणन्यायः इति एकः न्यायः प्रसिद्धः। तस्मात् इदानीं यागं भावयेत् इति यदा उच्यते तदानीम् अस्य समाधानम् इत्थं तत्र क्रियते। यागः न पुरुषार्थः, स्वर्गः पुरुषार्थत्वेन प्रसिद्धः। शास्त्रेण यः पुरुषार्थत्वेन प्रसिद्धः स एव भवति खलु पुरुषेण इष्यते। यागस्तु न पुरुषार्थत्वेन प्रसिद्धः, पुरुषार्थसाधनत्वेन प्रसिद्धः इति कृत्वा समानपदोपात्तोऽपि यागः अपुरुषार्थः इति कृत्वा साध्यत्वेन तस्य अन्वयः न भवति, साधनत्वेन एव तस्य अन्वयः भवति इति यागस्यैव फलभावना करणत्वं स्वीक्रियते। तस्मात् यागेन स्वर्गं भावयेत् इत्येव तत्र अन्वयः। अस्तु, यदा एतादृशः यागः अस्माभिः अनुष्ठेयः तत्र कः अधिकारी इति अस्माभिः विवेचनं कर्तव्यम्। अत्र पूर्वपक्षः एवं क्रियते, कामना तु सर्वेषां भवति। प्राणिषु अपि पश्यामः, पशुपक्षिषु अपि पश्यामः, एवं मनुष्येषु पश्यामः। देवाः अपि कामयन्ते इति तत्र तत्र श्रूयते। ऋषयः कामयन्ते, देवाः कामयन्ते। एवं कामना तु सर्वत्र भवति। आत्मनस्तु प्रियकामाय इति उच्यते खलु। सर्वेपि कामिनः एव भवन्ति। कामनायां तरतमभावः स्यात्। यस्मिन् यन्नास्ति तद् अवश्यं सः कामयते एव, यस्मिन् यदस्ति न कामयन्नाम। परन्तु कामना तु सामान्या भवति। तस्मात् कामनायां सत्यां तत्साधनं यः भवति कर्म, तस्मात् कर्माधिकारः सर्वेषामपि भवतु कामनायाः सामान्यात् इति यदा विषयः उपस्थितः भवति तत्र इदं समाधानम् अस्माभिः अधिकारी कः इति अवश्यं विविच्य विचारः कर्तव्यः। यदा कर्ता उच्यते क्वचित् कर्तुः विशेषणानि अपि श्रूयन्ते, क्वचित् तानि विशेषणानि अस्माभिः अर्थापत्य आक्षिप्य स्वीकर्तव्यानि भवन्ति। अतः कुत्र श्रूयते कर्तृविशेषणं, कुत्र श्रूयते, कुत्र कर्तृविशेषणम् अर्थाक्षिप्तं भवति इति किञ्चित् अवलोकयामः।
अग्निहोत्रं जुहुयात् स्वर्गकामः राजा राजसूयेन स्वाराज्यकामो यजेत वर्षासु रथकारो अग्निनादधीत एतया निषादस्थपतिं याजयेत् इत्यादीनि वाक्यानि अत्र अस्माभिः विवेचनीयानि भवन्ति। यदा अग्निहोत्रं जुहुयात् स्वर्गकामः इति काम्यं कर्म अस्माभिः स्वीक्रियते, अग्निहोत्र होमः स्वर्गस्य साधनम् इत्यवगम्यते। अग्निहोत्र होमः स्वर्गस्य साधनं, स्वर्गप्राप्त्यर्थम् अग्निहोत्र होमः अनुष्ठेयः इति। काम्यकर्मणि एतानि भवन्ति। नित्यकर्मणि अपि अधिकारिणः भवन्ति। नैमित्तिककर्मणि अपि अधिकारः कस्य, कः अधिकारी भवति इति तस्य विवेचनं कर्तव्यम्। तत्र काम्यकर्मणि आदौ विचारं कुर्मः। दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत अग्निहोत्रं जुहुयात् स्वर्गकामः इति यदा विचारः क्रियते तदानीम् अग्निहोत्रकर्मानुष्ठानार्थं कश्च अधिकारी इति अत्र यद्यपि अधिकारविशेषणं न श्रूयते, तानि विशेषणानि अत्र विधिना एव आक्षिप्यन्ते। अग्निहोत्र होम कर्मानुष्ठानार्थं कस्समर्थः, कश्च अधिकारी इति अधिकारी सामान्य लक्षणम् इत्थं तत्र अभीतम् अर्थी समर्थो विद्वान् यजेत इति। इदम् अधिकारी सामान्य लक्षणम्, अर्थी समर्थः विद्वान् यजेत इति। अर्थी इत्यनेन यश्च फलं कामयते सः अर्थयते, किं फलम् अर्थयते सः अर्थी। अत्र अर्थशब्देन धनम् अपि उच्यते, परन्तु यद्यपि तन्निकटे धनं नास्ति चेदपि धनसंग्रहं कृत्वा सः कर्तुम् अनुष्ठातुं शक्नोति इति कृत्वा अर्थी इत्यनेन फलार्थित्वम् एवं धनसामर्थ्यम् एतत् उभयमपि तत्र लक्षितं भवति। समर्थ इत्यनेन सर्वांग सामर्थ्यं तत्र अपेक्षितम्। अंगवैकल्यस्य तत्र निराकरणं कृतम्। यः सर्वांग समर्थो न भवति सः काम्यकर्मसु नाधिकरोति, नाधिक्रियते। तस्मात् समर्थ इत्यनेन सर्वांग सौष्ठवं, सर्वांग सामर्थ्यम् अपेक्षितम्। विद्वान् इत्यनेन बहवः विषयाः तत्र स्वीक्रियन्ते। कृत्वनुष्ठानार्थं यज्ञानम् अपेक्षितं तज्ज्ञानं तस्यैव भवति येन अर्थज्ञानम् अधिगतं स्यात्। कृत्वनुष्ठानार्थम् अपेक्षितम् अर्थज्ञानं विचारशास्त्राधीनम् अथवा वेदार्थशास्त्राधीनम्, वेदार्थाध्ययनाधीनम्। तस्मात् कृत्वनुष्ठानज्ञानसिद्ध्यर्थं तादृश वेदार्थज्ञानम् अपेक्षितम्। वेदार्थज्ञानं तदैव सिद्ध्यति यदा तेन वेदाध्ययनं कृतम्। वेदाध्ययनं तदा एव सिद्ध्यति कालः यः विहितः भवति तत्काले तत्कर्म यदि अनुष्ठितं तर्हि। एवम् अयमेव विधिः। फलोद्देशेन यागः येन विधिना विधीयते तादृश कर्मविधायकः एव इतराण्यपि विशेषणानि अर्थापत्या आक्षिपति इति हेतोः एतानि सर्वाण्यपि आक्षेपलभ्यानि। तस्मात् अश्रूयमाणान्यपि कर्तृविशेषणानि अत्र आक्षिप्यन्ते इति कृत्वा तादृश विशेषण विशिष्टः एव अधिकारी एतत् कर्मानुष्ठानं कर्तुं प्रभवति इति अत्र अर्थः सिद्ध्यति। क्वचित् विशेषणानि अपि तत्र श्रूयन्ते। शास्त्रेणैव
विशेषणानि उपदिष्टानि भवन्ति। यथा राजा राजसूयेन स्वराज्यकामो यजेत इति। स्वराज्यकामः सर्वोऽपि भवितुमर्हति, परन्तु तदर्थं राजसूयेन स्वराज्यकामो यजेत इति वाक्यमस्ति। परन्तु स्वराज्यकामः तत्र वस्तुतः अधिकारी, परन्तु वाक्ये एव तादृश पुरुषविशेषणं श्रुतम् इति हेतोः राज्ञः सतः एव तत्र अधिकारः। राजा एव तत्र राजा इति पदं क्षत्रियवाचकं भवति। क्वचित् किं भवति, साम्राट् इत्यपि च उच्यते। केवलं क्षत्रियः एव इमं यागम् अनुष्ठातुं न शक्नोति। क्षत्रियः सन् सम्राट् यः चक्रवर्ती भवति स एव एतादृशं कर्मानुष्ठातुम् अधिकरोति इत्यपि च उच्यते। अस्तु, तत्र विवादः नास्ति। यः पक्षः समीचीनः सः पक्षः स्वीकर्तुं शक्यते। तो उभावपि पक्षौ तत्र समीचीनावेव। अतः एतादृश विशेषण विशिष्टः यः अधिकारी स एव तत्र तादृशं कर्मानुष्ठानं कर्तुं प्रभवति। नित्यकर्माणि कानिचित् भवन्ति, तत्रापि एवं निमित्तं श्रुतमस्ति। यस्य आहिताग्नेः अग्निः गृहान् दहेत् सः अग्नये क्षामवते पुरोडाशम् अष्टाकपालं निर्वपेत् इत्यादौ गृहदाहादौ निमित्ते कर्म इदं विधीयते। यः आहिताग्निः भवति, आहिताग्नि नाम शास्त्रोक्त विधया यः अग्निम् उपासते, आधानसिद्धा अग्निः यस्य भवति, आधानसिद्धाग्निमान् यः भवति अहिताग्निः, सः यदि एतादृशं निमित्तं प्राप्नोति, अग्निः तस्य गृहं यदि दहति, तदानीम् इमाम् इष्टिं सः अनुतिष्ठेत्। एतादृशस्य अनुष्ठानस्य फलं भवति पापक्षयः। तस्मात् अत्रापि कर्ता निर्दिष्टः भवति। सर्वैरपि इयम् इष्टिः अनुष्ठातुं न शक्यते। अधिकारी भवति यस्य एतादृशं निमित्तं सञ्जातमस्ति, उपस्थितमस्ति। इतः परं मया वाक्यचतुष्टयं स्वीकृतम्। अग्निहोत्रं जुहुयात् स्वर्गकामः इति, राजा राजसूयेन स्वराज्यकामः इति, वर्षासु रथकारो अग्नीन् आदधीत इति, एवम् एतया निषादस्थपतिं याजयेत् इति। विद्वान् इति पदं मया स्वीकृत्य किञ्चिदुक्तम्। इतोपि किञ्चित् तत्र अश्रुतमपि विशेषणं वक्तुम् इच्छामि। केवलं विद्या नास्ति चेत् तादृशं कर्त्वनुष्ठान ज्ञानं विद्यया उत्पन्नं भवति चेदपि सः न अधिकारी भवति। आधानसिद्धा अग्निमत्ता अपेक्षते। यथा अध्ययनसिद्धा विद्या अपेक्षते, तथैव आधानसिद्धा अग्निमानेव तत्र अधिकारी भवति। अग्न्याधानं कृतम्, अग्न्याधानं कृत्वा कानिचन वर्षाणि अग्नेरुपासनं विधाय पश्चात् यदि उपासनं त्यक्तं तर्हि सोऽपि अधिकारी भवितुं नार्हति। तस्मात् यथा अध्ययनसिद्धा विद्या भवति, तथैव आधानसिद्धा अग्निमत्तापि कर्तृनुष्ठानं प्रति अधिकारिविशेषणं भवति इति कृत्वा अश्रुतम् अपि अश्रुतान्यपि एतानि विशेषणानि अवश्यम् अस्माभिः तत्र अनुसन्धेयानि भवन्ति। तादृशः एव भवति अधिकारी यः एतादृश विशेषण विशिष्टः भवति स एव। अत्र
प्रदर्शितः दृष्टान्तः वर्तते अथवा उदाहरणमस्ति, तद् किञ्चित् अहम् अत्र वर्णयितुम् इच्छामि। तत्र षष्ठाध्याये कस्य कस्य अधिकारः इति कृत्वा प्राणिपक्षिणामपि अधिकारो भवतु इति पूर्वपक्षी किञ्चित् तेषां वस्तुतः अस्माभिः इदम् अनुसन्धेयम् अवलोकनीयम् अस्ति इति कृत्वा तेषाम् अधिकारः भवतु इति यः आक्षेपः, आक्षेपार्थं तत्र याः युक्तयः प्रदर्शिताः ताः युक्तिः किञ्चित् अहमत्र वक्तुम् अभिलषामि। कानिचन वाक्यानि एवम् अस्माभिः श्रूयन्ते। श्वानः चतुर्दश्याम् उपवसन्ति, श्येनाः अष्टम्याम् उपवसन्ति। श्वानः चतुर्दश्याम् उपवसन्ति, श्येनाः अष्टम्यां, श्येनो नाम पक्षिविशेषः, ते अष्टम्याम् उपवसन्ति। बलिभुक् एकाकी न भुङ्क्ते इत्यादीनि वाक्यानि तत्र उद्धृतानि। उपवासस्तु धर्मबुद्ध्या वा क्रियते अथवा स्वास्थ्य संरक्षणार्थं वा क्रियते। उपवासस्य फलं तदेव। धर्मानुष्ठान अंगभूतम् उपवासं वयम् अनुतिष्ठामः अथवा स्वास्थ्यस्य परिरक्षणार्थं वैद्येन निर्दिष्टाः स्वास्थ्यस्य परिपालनं कुर्वन्तः वयम् उपवासम् अनुतिष्ठामः, येन स्वास्थ्यस्य दार्ढ्यम् अस्माभिः सम्पाद्यते। परम् अत्र ये श्वानः चतुर्दश्याम् उपवसन्ति, श्येनाः अष्टम्याम् उपवसन्ति, एकाकी बलिभुक् न भुङ्क्ते इत्यादीनि यानि वाक्यानि सन्ति, तानि वाक्यानि स्वास्थ्यम् आश्रित्य न प्रयुक्तानि। यदा स्वास्थ्यसम्बद्धः भवति अयम् उपवासः तदानीं चतुर्दश्यामेव भवतु, अष्टम्याम् एव भवतु इति तत्र नियमः कर्तुं न शक्यते। स्वास्थ्यस्य परिपालनं न केवलम् अष्टम्याम् अपेक्षितं न वा चतुर्दश्याम् अपेक्षितं, सर्वदा अपेक्षितं भवति। तस्मात् अस्मिन्नेव दिने उपवासः क्रियताम्, अस्मिन्नेव दिने न क्रियताम् इति स्वास्थ्यसम्बद्धः नियमस्तु न केनापि वक्तुं शक्यते। तस्मात् इदानीं किं वक्तव्यं, धर्मबुद्ध्या एव अत्र उपवासः क्रियते इति वक्तव्यम्। धर्मबुद्ध्या एव अत्र उपवासः क्रियते इति वक्तव्यम्। तर्हि धर्मबुद्ध्या अत्र उपवासः क्रियते चेत् धर्मानुष्ठाने पशुपक्षिणः अपि रताः, तादृश धर्मानुष्ठाने तेषां रुचिः, तेषां यत्नः अस्ति चेत् तर्हि धर्मेण यत् फलं लभ्यते तादृश फलं प्रत्यपि तेषाम् अधिकारस्तु सिद्ध्यति। तस्मात् तेषाम् अधिकारः कुतः अस्माभिः प्रत्याख्यातुं शक्यते, तेऽपि अत्र अधिकारिणो भवन्तु इति तत्र आक्षेपः। तदर्थं श्लोकः कश्चन तैः प्रयुक्तः, अस्पृश्यः अस्तु, मलीमसः अस्तु, अनियताहारः अस्तु, अत्युद्भटैः, दोषैरस्तु परश्चतैः परिवृतः, काकस्ततो काक्षतिः। यद्यपि बलिभुक् काकः एकाकी न भुङ्क्ते, भुङ्क्ते भोज्यमुपस्थितं समुपहूयैव स्वयं बान्धवान्, उपहूय स्वयं बान्धवान्, यस्सीदन् क्षुदया विचिन्तय ततो धन्यश्च पुण्यश्च कः। स्वयं बुभुक्षितः सन्नपि केवलागो भवति केवलादि इति यद् वेदवाक्यं, तस्य वेदवाक्यस्य अर्थं परिपालयन् धर्मानुष्ठानं कुर्वन् सः सर्वान् आहूय यथा भुङ्क्ते तादृश धर्मबुद्धिस्तत्र अस्ति। एतादृश धर्मबुद्ध्या अनुष्ठानरताः ये पशुपक्षिणः सन्ति तेषाम् अपेक्षया धन्यः पुण्यः कः भवितुमर्हति इति अत्र अभिप्रायः। तस्मात् तेषामपि अधिकारः भवतु इति पूर्वपक्षे इमाः युक्तयः, इमानि प्रमाणानि तत्र प्रदर्शितानि। परन्तु एतेषां सर्वेषामपि प्रत्याख्यानं तत्र कृतं
यद्यपि एतत् सर्वम् अस्ति तथापि अस्माभिः एतेषां सर्वेषामपि समन्वयः कर्तुं शक्यते। परन्तु कर्मानुष्ठाने स एव अधिकारी यश्च अर्थी समर्थः विद्वान् स्यात्। केवलं धर्मबुद्ध्या क्रियमाणस्य अनुष्ठानस्य तादृशी योग्यता न भवति। एतेषां वाक्यानाम् अर्थः अन्यथा एव अस्माभिः उपपादनीयः, उपपादयितुं शक्यते। एते ये पशुपक्षिणः धर्मानुष्ठानं कुर्वन्ति कैमुतिकन्यायेन अर्थवादवाक्यानि इमानि इति कथ्यन्ते। श्येनाः एव अष्टम्याम् उपवसन्ति, किं पुनर्विद्वांसो मनुष्याः। श्वानः एव चतुर्दश्याम् उपवसन्ति, किं पुनः विद्वांसः विवेकिनः मनुष्याः। आहार निद्रा भयमैथुनं च सामान्यमेतत् पशुभिर्नराणां धर्मो ह्येको अधिको विशेषः धर्मैर्विहीनाः धर्मेण हीनाः पशुभिः समानाः इति यदि कथ्यते तादृश धर्मबुद्धिः तेषाम् एव यदि अस्माभिः तेषु अवलोक्यते तर्हि अस्माभिः न क्रियते चेत् तादृशं पापम् अस्माभिरनुष्ठितं भवति। तस्मात् जागरूको भव इति अस्माकं जागृतिम् उत्पादयितुम् एतादृशानि वाक्यानि तत्र उपदिष्टानि वेदे इति तेषां समाधानम् उच्यते। तस्मात् किं वक्तव्यम्, अर्थी समर्थो विद्वान् यजेत इति यः नियमः अस्माभिः अत्र आश्रितः, यानि अधिकारी विशेषणानि आक्षिप्तानि तादृश विशेषण विशिष्टः एव कर्ता अत्र अधिकरोति नान्यः इति अधिकारविधिना निर्णयः क्रियते। तर्हि कः सः तादृशः भवति? अध्ययनसिद्धा विद्या यस्य भवति, आधानसिद्धा अग्निमत्ता यस्य भवति, तादृशः एव अत्र अधिकारी। तर्हि अध्ययनसिद्धं ज्ञानं कस्य भवति, आधानसिद्धा अग्निमत्ता कस्य भवति इति पुनः तत्र विचारः कर्तव्यः भवति। तदर्थं शास्त्रेण उपायाः नियमाः प्रोक्ताः, तादृश नियमाः तत्र प्राप्ताः। अतः एतादृश नियमविशिष्टः यः भवति स एव अत्र अधिकारी इति अधिकारिणः निरूपणम्। एतादृश फलस्वाम्य संबंध बोधको भवति अधिकारविधिः। एतादृश विशेषण विशिष्टः यः भवति, कर्मजन्य फलभोक्तृत्व समानाधिकरण कर्तृत्व विशिष्टः यः भवति स एव अधिकारी इति अधिकारविधेः व्याप्तिः। तर्हि इदानीं तृतीयं वाक्यम् अस्माभिः दृष्टम्। वर्षासु रथकारो अग्निनादधीत इति। तर्हि रथकार शब्दार्थः कः इति अत्र विवेचितः। रथं करोति इति रथकारः इति यदि समासः क्रियते इत्युक्ते सर्वेषामपि आधानसिद्धा अग्निमत्ता यथा सिद्धा स्यात् तदर्थम् आधानमपि विहितमस्ति। वसन्ते ब्राह्मणो अग्निनादधीत, ग्रीष्मे राजन्यः शरदिवैश्यः इति। तेषाम् आधानस्य अग्नि उपासनार्थम् अग्नि संस्कारार्थम् आधानस्य कालः विहितः, आधानमपि विहितमस्ति। एवं वर्षासु रथकारो अग्निनादं किञ्चित् वाक्यं श्रुतं तत्र। वर्षाकालः रथकारस्य आधानार्थं विहितः इत्यर्थः। तत्र वर्षासु रथकारो अग्निनादधीत इत्यत्र रथं करोति इति उत्पत्त्या यत्र अग्न्याधानं विहितम् इति सन्देहः प्रादुर्भवति। अस्य समाधानम् इत्थम् उच्यते, रथं करोति इति व्युत्पत्त्यपेक्षया सौधन्वनापरपर्यायः रथकारो नाम कश्चन जातिविशेषः इति यदि स्वीक्रियते, व्युत्पत्त्यपेक्षया रूढेः प्राबल्यात् योगाद्रूढिर्बलीयसी इति न्यायेन सौधन्वनाख्यः कश्चन वर्णविशेषः जातिविशेषः स्वीक्रियते।
तस्मै अयम् आधानस्य कालः इति तेन तत्र निर्णयः क्रियते। तर्हि इदानीं पूर्वोक्तः आक्षेपः अत्रापि उपतिष्ठते। सः आक्षेपः अत्रापि उपस्थितो भवति। यथा आधानसिद्धा अग्निमत्ता अथवा अध्ययनविधिसिद्धा विद्या यस्य भवति स एव खलु अधिकारी। वर्षासुरथकारो अग्निनादधीत इति अग्न्याधानं तु विहितम्। अग्न्याधानार्थम् अध्ययनविधिसिद्धा विद्या तु अपेक्षते। तस्य विद्या कथम् इति प्रश्ने सति तस्य समाधानमुच्यते। अत्र तादृश अपेक्षित ज्ञानं तस्मिन् उपदिश्यते। तस्मादेव अत्र अग्नेः संस्कारः न क्रियते। यथा इतरत्र आधानम् अग्निसंस्कारार्थम्, अत्र आधानं न अग्निसंस्कारार्थम्। तस्य फलम् अस्ति। अत्र इतरत्र विहितेषु आधानेषु संस्कारः एव फलम्। संस्कारस्य फलम् इत्युक्ते संस्कारः कुत्र? उपयुक्तस्य वा संस्कारः, उपयोक्ष्यमाणस्य वा संस्कारः? तत्र यद् आधानं विहितं तद् आधानविहित कर्मणा आधानेन सिद्धाया अग्निमत्ता तादृश संस्कृतः अग्निः उत्तरत्र क्रतुषु उपयुज्यते इति कृत्वा तादृश संस्कारः उत्तरक्रतुषु उपयुक्तो भवति। संस्कारस्य उपयोगः अत्र अस्ति। परन्तु अत्र रथकारस्य यद् आधानं विहितं तत्र यदि संस्कारः उच्यते सः संस्कारः उत्तरक्रतुषु उपयुक्तः स्यात्। तादृश उत्तरक्रतुषु तस्य अधिकारो नास्ति इति कृत्वा आधानं विहितं तद् आधानं स्वर्गार्थम् इति स्वीक्रियते। आधास्य फलं स्वर्गः। यदि रथकारः अग्न्याधानं वर्षाकाले तर्हि तादृशस्य आधानस्य फलं भवति स्वर्गः। तस्मात् केवलम् आधानमात्रे एव तस्य अधिकारः, उत्तरक्रतुषु तस्य अधिकारः नास्ति। एवमेव एतया निषादस्थ्य पतिञ्याजयेत् इत्यत्रापि कथम् इति चेत् निषादानां स्थपतिः, निषादश्चासौ स्थपतिः इति तत्र यदा समास्यते तदानीमपि निषादश्चासौ पतिश्च निषाद स्थपतिः इति समासः क्रियमाणे लाघवमस्ति इति कृत्वा तत्रैव आक्षेपादेव अपेक्षित सामग्रीः संकलय्य तत्र अस्माभिः सा इष्टिः अनुष्ठीयते। एवं एतादृश कर्मसु अधिकारः स्त्रियाः अधिकारः अस्ति वा, एवं देवानाम् अधिकारः वर्तते वा, एवं बहुविधविचाराः अत्र प्रवर्तिताः। स्त्रीणां यद्यपि स्वातन्त्र्येण अधिकारः नास्ति, तत्र स्त्रीणां तु पुरुषेण सहैव अधिकारः। दम्पत्यो सहाधिकारः इति नियमात् केवलं पुरुषस्यापि अधिकारः नास्ति, केवलं स्त्रीणामपि अधिकारः नास्ति, दम्पत्योरेव सहाधिकारः। यदि तादृशः सहाधिकारः न क्रियते, नाश्रीयते, न नियम्यते चेत् एकस्मिन्नेव कर्मणि कानिचन अंगानि केवलं पुरुषेणैव अनुष्ठेयानि भवन्ति, कानिचन कर्माणि केवलं स्त्रिया एव अनुष्ठेयानि भवन्ति। पुरुषकर्तृक प्रयोगे स्त्रीकर्तृकानुष्ठानस्य वैकल्यं, स्त्रीकर्तृक प्रयोगे पुरुषकर्तृक अंगानुष्ठानस्य वैकल्यम् इति अंगवैकल्यं यदा भवति तदानीं तत्र निर्दिष्टं फलं न भवति। यतोहि यदा प्रधानस्य फलजनकत्वम् अस्माभिरङ्गीक्रियते न केवलं प्रधानः अंगं फलं जनयितुं क्षमः, अंगैरुपकृतस्यैव प्रधानस्य तादृशं सामर्थ्यम् अस्माभिः अवलोकितं, तादृशं दृष्टम्।
यथा अस्माभिरुच्यते प्रयाजादिभिः उपकृताभ्यां दर्शपूर्णमासाभ्यां स्वर्गं भावयेदिति, तत्र प्रयाजादयः अङ्गभूताः, तादृश अङ्गभूतानां यागानां फलं तु प्रधानोपकारकत्वमेव। तेषां यदा अनुष्ठानं न क्रियते अङ्गजन्यम् अपूर्वं न भवति इति कृत्वा अङ्गवैकल्ये सति प्रधानस्यापि अनुष्ठानेन निर्दिष्टं फलं न भवति इति कृत्वा कृतोः वैगुण्यं भवति। अतः काम्यकर्म यदा अनुष्ठीयते अस्माभिः तदानीं समर्थस्यैव अधिकारः। तत्र सांगोपांगानुष्ठान समनन्तरमेव निर्दिष्टं काम्यं फलं जायते, नो चेत् न जायते। अतः एव काम्यकर्मसु इतोपि वैलक्षण्यमस्ति। सर्वांग समर्थस्यैव अर्थी समर्थो विद्वान् यजेत इति इदं तत्त्वम्, अयं नियमः काम्ये तु अवश्यम् अस्माभिः परिपालनीयमेव भवति, परिपालनीयः अयं नियमः। परन्तु नित्यनैमित्तिकस्थलयोस्तावत् किञ्चित् नियमे परिष्कारः क्रियते। यतोहि नित्यनैमित्तिकयोः फलं तु पापक्षयः एव। तादृश पापक्षयस्तु प्रधानानुष्ठानेनापि भवति। यद्यपि अंगानुष्ठानं तस्य नास्ति चेदपि प्रधानानुष्ठानेन तादृशं निर्दिष्टं फलं प्रत्यवायरूप पापक्षय भवति इति कृत्वा यः न समर्थः तस्यैव अयं नियमः। सर्वाङ्गसमर्थस्य तु अंगसहित प्रधानानुष्ठानं नित्यनैमित्तिकयोरपि अनिवार्यम्। यश्च न समर्थः तस्य तु प्रधानानुष्ठानेनापि नित्यनैमित्तिकयोः निर्वाहः भवितुम् अर्हति भवति इति कृत्वा तत्र प्रधानस्य अनुष्ठाने कृते नास्ति विप्रतिपत्तिः। एवं यदा कर्मानुष्ठानं करोति एतादृश विशेषण विशिष्टः एव कर्ता तादृशः एव अधिकारी भवति। तादृश कर्म कर्तृत्वं फलभोक्तृत्वं तस्यैव भवति इति कृत्वा तादृश फलसम्बन्धबोधको विधिः अधिकारविधिः। तस्मात् केवलम् इदं शास्त्रं न अध्ययनार्थम् अथवा न केवलम् अक्षरग्रहणात्मकम् इदं शास्त्रम् अक्षरग्रहणम् अर्थज्ञानं विचारशास्त्रं कृत्वनुष्ठानम् अपेक्षित फलावाप्तिः तावत्पर्यन्तम् अस्य शास्त्रस्य अस्ति गरिमा महिमा एवं सीमा इति कथयन् एतादृश कृत्वनुष्ठान सम्बद्धः अयं विषयः मया यथाशक्ति यथामति अत्र प्रतिपादितः। वस्तुतः बहवः विचाराः अत्र वक्तव्याः सन्ति, परन्तु अध्यायस्य संग्रहः एव मया अत्र भवतां पुरः स्थापितः। एतावता कालेन यो यः मया विषयः उपस्थापितः तादृशस्य विषयोपस्थापनार्थस्य अवसरः कल्पितः गुरुकल्पैः त्रिपाठिमहाभागैः। तेभ्यः भूयो भूयः प्रणामाः। ये च शोधछात्राः शोधविद्वांसः उपस्थिताः सन्ति तेभ्यः सर्वेभ्यः मदीयान् धन्यवादान् आविष्कृत्य यद्यत्र अस्ति भवतां सन्देहः जिज्ञासा प्रश्नाः तानि यथाशक्ति यथामति परिहर्तुं यतिष्ये इति एतावदेव उक्त्वा विस्तरादत्र विरमामि। भूयो भूयः सर्वेभ्यः भवद्भ्यः धन्यवादाः।